ॐ नमः सिद्धेभ्य श्री वीतरागाय। ओम नमः शिवाय, ओम नमः शिवाय, श्री वीतरागाय नमः। ओम नमः भगवते श्रीमते पांच तीर्थंकराय द्वादश गण परमेशिताय शुक्ल ज्ञान पवित्राय स्वयं गुरु सिद्धाय बद्धाय परमात्मने परम शुभाय जलोकमय व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत अज्ञानाय अनंत सुखाय सिद्धाय बद्धाय अनंत वीरा त्रिलोक वंशकराय सत्य ज्ञान सत्य ब्रह्मणे धैर्य फल मंडल मंडिताय ऋषि आरिका शावक शाविका प्रमुख शत्रु संग उपसर्ग विनाशनाय घाती कर्म विनाशनाय अघाती कर्म विनाशनाय अपादम अस्माकं श्रेष्ठ श्रीमान संकल्प जी सा परिवार से, रविकांत जी सा परिवार से, मंजू जी सा परिवार से, ममता जी सा परिवार से, श्रेष्ठ श्रीमान गौरव जी, रजनी जी, मेरू जी सा परिवार से एवं समस्त संतान मैदान संयुक्त परिवार से केस कली जी के निरंतर स्वागत हेतु श्रेष्ठ श्रीमान प्रदीप कुमार जी के स्वास्थ्य लाभ हेतु, दीपक जी पूजा जी के स्वास्थ्य लाभ हेतु आरोग्यार्थं च व्याधिं जन्तु व्याधिं जन्तु व्याधिं जन्तु मृत्यु छिन्छन्मनने अति कामं छिन्छन्मनने अति कामं बलि कामं क्रोधं पापं वैरं शत्रुभयं शग्निभयं सराज्यभयं सदुष्टभयं सशत्रुभयं सचोरभयं समृगभयं सर्पमन्त्रं ससूर्योगं सक्षयरोगं सकुष्ठरोगं सक्रोधरोगं सनर्मार्यं सगजमार्यं सहस्रमार्यं सगुणमार्यं समहस्यमार्यं सधान्यमार्यं सवृक्षमार्यं सगुणमार्यं सपद्ममार्यं सपुष्पमार्यं सफलमार्यं सराष्ट्रमार्यं सदेशमार्यं सविश्वयानि सवेताल शाखी डाकनी भयानि सवेदनीयं सम्मोहनीयं सकर्माष्टकम। ओम सुदर्शन महाराज मन चक्रक्रम सत्य तेजो बल शौर्य शांति कुरु सब जीवानंदनम सब जनानंदनम सब भव्यानंदनम सब गोकुलानंदनम सब ग्रामानंदनम सब त्रिलोकानंदनम सर्वं यज सर्वं दुःखं हन दह दह पच पच कुट कुट शीघ्रं शीघ्रं यत् शिवं तद् लोकेषु यद्यदर्शनमजितम् अभ्यर्थक्षयम् आरोग्यं स्वस्तिरस्तु विदेति शिवमस्तु। धन धन सदा सुचन्द्र मांसपुर बलि वर्धमान पुष्पदन शीतल मुंशीमय नवीना पार्श्वनाथ इत्यभ्यो नमः। श्री शांतिरस्तु शिवमस्तु जयमस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु अभिवृद्धिरस्तु कुल गुण धन धन सी सधन बल आरोग्य वृद्धिरस्तु। ओम नमो ओम नमो नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थ भवतु। ओम नमो ते भगवते श्रीमते प्रेक्षीय से दोष कमलासाय दिव्य तेज मूर्ति नमः। श्री शांतिनाथ शांतिकर सर्व गुण विनाशनाय सर्व रोग मृत्यु विनाशनाय सर्व चोपद्रव विनाशनाय सब शाम डावर विनाशनाय। ओम ह्रां ह्रीं ह्रं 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 असि अवसनः सर्व देशश्चतुर्विंशति सथैव।